ॐ गं गणपतये नमः। श्री गौरी शंकर जी महाराज की जय। श्री धूनी वाले दादाजी महाराज की जय। श्री सद्गुरु नारायण प्रभु की जय। श्री हरिहर भोले भगवान की जय। श्री गुरु भोले बाबा जी महाराज की जय। मात्र नर्मदे हर सच्चे दरबार की जय। अटल छत्र की जय। ओम नमः पार्वती पतये हर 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 महादेव। श्री गौ माता की जय। ओम अस्य श्री गुरु गीता स्तोत्र मंत्रस्य भगवान् सदाशिवः ऋषि नानाविधानि छन्दांसि श्री गुरु परमात्मा देवता हम बीजम सह शक्ति क्रौम कीलकम श्री गुरु प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ करन्यासः। ओम हम साम सूर्यात्मने अंगुष्ठाभ्यां नमः। ओम हम सीं सोमात्मने तर्जनीभ्यां नमः। ओम हम सुं निरंजनात्मने मध्यमाभ्यां नमः। ओम हम सैं निराभसात्मने अनामिकाभ्यां नमः। ओम हम सौम अतनो सूक्ष्मात्मने कनिष्ठिकाभ्यां नमः। ओम हम सह अव्यक्तात्मने करतलकर पृष्ठाभ्यां नमः। इति करन्यासः। अथ हृदयादिन्यासः। ओम हम सां सूर्यात्मने हृदयाय नमः। ओम हम सीं सोमात्मने शिरसे स्वाहा। ओम हम सुं निरंजनात्मने शिखायै वषट्। ओम हम सैं निराभसात्मने कवचाय हुम्। ओम हम सौं अतनु सूक्ष्मात्मने नेत्रत्रयाय वषट्। ओम हम सह अव्यक्तात्मने अस्त्राय फट्। इति हृदयादिन्यासः। अथ ध्यानम्। हंसाभ्यां परिवृत्तपत्रकमलैर्दिव्यैर्जगत्कारणैर्विश्वोत्कीर्णमनेकदेहनिलये स्वच्छन्दमात्मेच्छया तद्योतं पदशाम्भवं तु चरणं दीपाङ्कुरग्राहिणम् प्रत्यक्षाक्षर विग्रहं गुरुपदं ध्यायेद्विभुं शाश्वतम्। श्री गुरु गीता अथ प्रथमोऽध्यायः। अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्त जगदाधार मूर्तये ब्रह्मणे नमः। ऋषया ऊचुः सूत सूत महाप्राज्ञा निगमागमपारगम् गुरुस्वरूपमस्माकं ब्रूहि सर्वमलापहम्। यस्य श्रवणमात्रेण देहि दुःखाद्विमुच्यते येन मार्गेण मुनयः सर्वज्ञत्वं प्रपेदिरे। यत्प्राप्य न पुनर्याति नरः संसारबन्धनम् तथाविदं परं तत्त्वं वक्तव्यमधुना त्वया।
गुह्यादगुह्यतमं सारं गुरुगीता विशेषता त्वत्प्रसादाच्च श्रोतव्या तत्सर्वं ब्रूहि सूतना इति सम्प्रार्थिता सूतो मुनिसंज्ञैर्मुहुर्मुहुः कुतूहलेन महता प्रोवाच मधुरं वच सूत उवाच शृणुध्वं मुनयः सर्वे श्रद्धया परया मुदा वदामि भवरोगाग्निं गीतां मातृस्वरूपिणीं पुरा कैलासशिखरे सिद्धगन्धर्वसेविते तत्र कल्पलता पुष्प मन्दिरेऽत्यन्तसुन्दरे व्याघ्राजिने समासीनं शुकादि मुनिवन्दितं बोधयन्तं परं तत्त्वं मध्ये मुनिगणे क्वचित् प्रणम्रवदनाशश्वन् नमस्कुर्वन्तमादरात् दृष्ट्वा विस्मयमापन्ना पार्वती परिपृच्छति पार्वत्योवाच ॐ नमो देवदेवेश परात्पर जगद्गुरो त्वां नमस्कुर्वते भक्त्या सुरासुरनरा सदा विधि विष्णुर्महेन्द्राद्यैर्वन्द्य खलु सदा भवान् नमस्करोषि कस्मै त्वं नमस्काराश्रयः किल दृष्ट्वैवत्कर्म विपुलम् आश्चर्यं प्रतिभाति मे किमेतन्न विजानेऽहं कृपया वद मे प्रभो भगवन् सर्वधर्मज्ञं व्रतानां व्रतनायकं ब्रूहि मे कृपया शम्भो गुरुमाहात्म्यमुत्तमम् केन मार्गेण भो स्वामिन् देहि ब्रह्ममयो भवेत् तत्कृपां कुरु मे स्वामिन् नमामि चरणौ तव इति सम्प्रार्थिता शश्वन् महादेवो महेश्वर आनन्दभरति स्वान्ते पार्वतीमिदमब्रवीत् महादेव उवाच न वक्तव्यमिदं देवी रहस्याते रहस्यकम् न कस्यापि पुरा प्रोक्तं त्वद्भक्त्यर्थं वदामि तत् मम रूपासि देवी त्वमतस्तत्कथयामि ते लोकोपकारकः प्रश्नो न केनापि कृतः पुरा यस्य देवे परा भक्तिर्यथा देवे तथा गुरौ तस्यैते कथिता ह्यर्था प्रकाशन्ते महात्मना यो गुरु स शिवः प्रोक्तो यः शिवः स गुरु स्मृता विकल्पं यस्तु कुर्वीत स नरो गुरुतल्पगा दुर्लभं त्रिषु लोकेषु तच्छृणुष्व वदाम्यहम् गुरु ब्रह्म विना नान्या सत्यं सत्यं वरानने वेदशास्त्र पुराणानि चेतिहासादिकानि च मन्त्रयन्त्रादि विद्यानां मोहनोच्चाटनादिकं शैवशाक्तागमादीनि ह्यन्ये च बहवो मता अपभ्रंशाः समस्तानां जीवानां भ्रान्तचेतसां जपस्तपो व्रतं तीर्थं यज्ञो दानं तथैव च गुरुतत्त्वमविज्ञाय सर्वं व्यर्थं भवेत् प्रिये गुरुबुद्ध्यात्मनो नान्यत् सत्यं सत्यं वरानने तल्लाभार्थं प्रयत्नस्तु कर्तव्यश्च मनीषिभिः गूढा विद्या जगन्माया देहश्चाज्ञानसम्भव विज्ञानं यत्प्रसादेन गुरुशब्देन कथयते यदङ्घ्रिकमलद्वन्द्वं द्वन्द्वतापनिवारकं तारकं भवसिन्धोश्च तं गुरुं प्रणमाम्यहम् देहि ब्रह्म भवेद्यस्मात् त्वत्कृपार्थं वदामि तत्
सर्वपापविशुद्धात्मा श्रीगुरोः पादसेवनात् सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः गुरोः पादोदकं पीत्वा शेषं शिरसि धारयन् शोषणं पापपङ्कस्य दीर्पणं ज्ञानतेजसा गुरोः पादोदकं सम्यक् संसारार्णवतारकम् अज्ञानमूलहरणं जन्मकर्म निवारकं ज्ञानविज्ञानसिद्ध्यर्थं गुरुपादोदकं पिबेत् गुरुपादोदकं पानं गुरोरुच्छिष्टभोजनं गुरुमूर्तेः सदा ध्यानं गुरोर्नाम्नः सदा जपः स्वदेशिकस्यैव च नाम कीर्तनं भवेदनन्तस्य शिवस्य कीर्तनं स्वदेशिकस्यैव च नाम चिन्तनं भवेदनन्तस्य शिवस्य चिन्तनं यत्पादरेणुरेर्नित्यं कोऽपि संसारवारिधौ सेतुबन्धायते नाथं देशिकं तमुपास्महे यदनुग्रहणमात्रेण शोकमोहौ विनश्यत तस्मै श्रीदेशिकेन्द्राय नमोऽस्तु परमात्मने यस्मादनुग्रहं लब्ध्वा महज्ञानमुत्सृजेत् तस्मै श्रीदेशिकेन्द्राय नमश्चाभीष्टसिद्धये काशीक्षेत्रं निवासश्च जाह्नवी चरणोदकम् गुरुविश्वेश्वर साक्षात् तारकं ब्रह्म निश्चय गुरुसेवागया प्रोक्ता देह स्याद्दक्षयो वटः तत्पादं विष्णुपादं स्यात् तत्र दत्तमनस्ततं गुरुमूर्ति स्मरेन्नित्यं गुरुर्नाम सदा जपेत् गुरोराज्ञं प्रकुर्वीत गुरोरन्यं न भावयेत् गुरुवक्त्रे स्थितं ब्रह्म प्राप्यते तत्प्रसादतः गुरोर्ध्यानं सदा कुर्यात् कुलस्त्री स्वपतिं यथा स्वाशरं च स्वजातिं च स्वकीर्तिं पुष्टिवर्धनम् एतत् सर्वं परित्यज्य गुरुमेव समाश्रयेत् अनन्याश्चिन्तयन्तो ये सुलभं परमं सुखम् तस्मात् सर्वप्रयत्नेन गुरोराराधनं कुरु गुरुवक्त्रे स्थिता विद्या गुरुभक्त्या च लभ्यते त्रैलोक्ये स्फुटवक्तारो देवर्षि पितृमानवा गुकारश्चान्धकारो हि ऋकारस्तेज उच्यते अज्ञानग्रासकं ब्रह्म गुरुरेव न संशय गुकारो भवरोगः स्यात् ऋकारस्तन्निरोधकृत् भवरोगहरत्याच्च गुरुरित्यभिधीयते गुकारश्च गुणातीतो रूपातीतो ऋकारक गुणरूपविहीनत्वात् गुरुरित्यभिधीयते गुकारः प्रथमो वर्णो मायादिगुणभासकः ऋकारोऽस्ति परं ब्रह्म मायाभ्रान्ते विमोचनम् एवं गुरुपदं श्रेष्ठं देवानामपि दुर्लभम् गरुडो रगगन्धर्व सिद्धादिसुरपूजितम् ध्रुवं देहि मुमुक्षूणां नास्ति तत्त्वं गुरो परम् गुरोराराधनं कुर्यात् स्वजीवत्वं निवेदयेत् आसनं शयनं वस्त्र वाहनं भूषणादिकम् साधकेन प्रदातव्यं गुरुसन्तोषकारणम् कर्मणा मनसा वाचा सर्वदाराधयेत् गुरुम् दीर्घदण्डं नमस्कृत्य निर्लज्जौ गुरुसन्निधौ शरीरमिन्द्रियं प्राणमर्थस्वजनबान्धवान् आत्मदारादिकं सर्वं सद्गुरुभ्यो निवेदयेत् गुरुरेको जगत् सर्वं ब्रह्म विष्णु शिवात्मकम्
गुरोः परतरं नास्ति तस्मात् सम्पूजयेत् गुरुम् सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजम् वेदान्तार्थप्रवक्तारम् तस्मात् सम्पूजयेत् गुरुम् यस्य स्मरणमात्रेण ज्ञानमुत्पद्यते स्वयं स एव सर्वसम्पत्ति तस्मात् सम्पूजयेत् गुरुम् कृमिकोटिभिराविष्टम् दुर्गन्धकुलदूषितम् अनित्यम् दुःखनिलयम् देहम् विद्येवरानने संसारवृक्षमारूढा पतन्ति नरकार्णवे यस्माद्नुद्धरते सर्वान् तस्मै श्रीगुरवे नमः गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः अज्ञानातिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः स्थावरं जङ्गमं व्याप्तं यत्किञ्चित् सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः चिन्मयं व्यापितं सर्वं त्रैलोक्यं सचराचरम् असित्वं दर्शितं येन तस्मै श्रीगुरवे नमः निमिषन्निमिषार्ध्वा यद्वाक्यादै विमुच्यते स्वात्मानं शिवमालोक्य तस्मै श्रीगुरवे नमः चैतन्यं शाश्वतं शान्तं व्योमातीतं निरञ्जनं नादबिन्दुकलातीतं तस्मै श्रीगुरवे नमः निर्गुणं निर्मलं शान्तं जङ्गमं स्थिरमेव च व्याप्तं येन जगत्सर्वं तस्मै श्रीगुरवे नमः स पिता स च मे माता स बन्धुः स च देवता संसारमोहनाशाय तस्मै श्रीगुरवे नमः यत्सत्त्वेन जगत्सत्यं यत्प्रकाशेन भाति तत् यदानन्देन नन्दन्ते तस्मै श्रीगुरवे नमः यस्मिन् स्थितमिदं सर्वं भाति यद्भानरूपतः प्रियं पुत्रादि यत्प्रीत्या तस्मै श्रीगुरवे नमः येनेदं दर्शितं तत्त्वं चित्तचैत्यादिकं तथा जाग्रत्स्वप्नसुषुप्त्यादि तस्मै श्रीगुरवे नमः यस्य ज्ञानमिदं विश्वं न दृश्यं भिन्नभेदतः सदैकरूपरूपाय तस्मै श्रीगुरवे नमः यस्य ज्ञातं मतं तस्य मतं यस्य न भेदस अनन्यभावभावाय तस्मै श्रीगुरवे नमः यस्मै कारणरूपाय कार्यरूपेण भाति यत् कार्यकारणरूपाय तस्मै श्रीगुरवे नमः नानारूपमिदं विश्वं न केनाप्यस्ति भिन्नता कार्यकारणरूपाय तस्मै श्रीगुरवे नमः ज्ञानशक्तिसमारूढ तत्त्वमालाविभूषणे भुक्तिमुक्तिप्रदात्रे च तस्मै श्रीगुरवे नमः अनेकजन्म सम्प्राप्त कर्मबन्धविदाहिने ज्ञानानिलप्रभावेन तस्मै श्रीगुरवे नमः शोषणं भवसिन्धोश्च दीपनं क्षरसम्पदां गुरोपादोदकं यस्य तस्मै श्रीगुरवे नमः न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः न गुरोरधिकं ज्ञानं तस्मै श्रीगुरवे नमः मन्नाथ श्रीजगन्नाथो मद्गुरु श्री जगद्गुरु ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः
गुरुरादिरनादिश्च गुरुः परमदैवतम् गुरुमन्त्रसमो नास्ति तस्मै श्रीगुरवे नमः एक एव परो बन्धुर्विषमे समुपस्थिते गुरुः सकलधर्मात्मा तस्मै श्रीगुरवे नमः गुरुमध्ये स्थितं विश्वं विश्वमध्ये स्थितो गुरुर्विश्वं न चान्योऽस्ति तस्मै श्रीगुरवे नमः भवारण्यप्रविष्टस्य दिङ्मोहभ्रान्तचेतसा येन सन्दर्शितः पन्था तस्मै श्रीगुरवे नमः तापत्रयाग्नितप्तानामशान्तप्राणिनां भुवि यस्य पादोदकं गङ्गा तस्मै श्रीगुरवे नमः अज्ञानसर्पदंष्टानां प्राणिनां कश्चिकित्सकः सम्यग्ज्ञानमहामन्त्र वेदिनं सद्गुरो विना हेतवे जगतामेव संसारार्णवसेतवे प्रभवे सर्वविद्यानां शम्भवे गुरवे नमः ध्यानमूलं गुरोर्मूर्ते पूजामूलं गुरोः पदम् मन्त्रमूलं गुरोर्वाक्यं मुक्तिमूलं गुरोः कृपा सप्तसागरपर्यन्तं तीर्थस्नानफलं तु यत् गुरुपादपयो बिन्दो सहस्रांशेन तत्फलम् शिवे रुष्टे गुरुस्त्राता गुरौरुष्टे न कश्चन लब्ध्वा कुलगुरो सम्यक् गुरुमेव समाश्रयेत् मधुलुब्धो यथा भृङ्ग पुष्पात् पुष्पान्तरं व्रजेत् ज्ञानलुब्धस्तथा शिष्यो गुरोर्गुर्वन्तरं व्रजेत् वन्दे गुरुपदद्वन्द्वं वाङ्मनातीतगोचरम् श्वेतरक्तप्रभाभिन्नं शिवशक्त्यात्मकं परम् गुकारं च गुणातीतं रुकारं रूपवर्जितं गुणातीतमारूपं च यो दद्यत् स गुरुस्मृता अत्रिनेत्र शिव साक्षात् विबाहुश्चरिस्मृता यो चतुर्वदनो ब्रह्मा श्रीगुरुः कथितप्रिये अयं मयाञ्जलिर्बद्धो दयासागरसिद्धये यदनुग्रहतो जन्तोश्चित्रसंसारमुक्तिभाक् श्रीगुरो परमं रूपं विवेकचक्षुरग्रत मन्दभाग्यान् पश्यन्ति अन्धा सूर्योदयं यथा कुलानां कुलकोटीनां तारकस्तत्र तत्क्षणात् अतस्तं सद्गुरो ज्ञात्वा त्रिकालमभिवादयेत् श्रीनाथचरणद्वन्द्वं यस्यां दिशि विराजते तस्यां दिशि नमस्कुर्यात् भक्त्या प्रतिदिनं प्रिये साष्टाङ्ग प्रणिपातेन स्तुवन् नित्यं गुरुं भजेत् भजनास्थैर्यमाप्नोते स्वस्वरूपमयो भवेत् दूर्भ्यां पद्भ्यां च जानुभ्या मूर्षा शिरसा दृशा मनसा वचसा चेति प्रणामोष्टाङ्ग उच्यते तस्य दिशे सततमज्जलिरेष नित्यं प्रक्षिप्यतां मुखरितैर्मधुरै पशूनैः जागर्ति यत्र भगवान् गुरुचक्रवर्ती विश्वस्थितिप्रलयनाटक नित्यसाक्षी अभ्यस्तैकमुदीर्घकाल विमलैर्व्याधिप्रदैर्दुष्करैः प्राणायामशतैरनेककरणैर्दुःखात्मकैर्दुर्जये यस्मिन्नभ्युदिते विनश्यति बलिवायुः स्वयं तत्क्षणात् प्राप्तुं तत्सहजस्वभावमनिशं सेवेत चैकं गुरुम् ध्यानं विना मुक्तिपदं लभ्यते गुरुभक्तिता गुरुप्रसादतो नान्यत् साधनं गुरुमार्गिणां यस्मात् परतरं नास्ति नेति नेतीति वै श्रुति मनसा वचसा चैव सत्यमाराधयेत् गुरुं गुरोः कृपा प्रसादेन ब्रह्म विष्णु शिवादय सामर्थ्यमा भजन् सर्वे सृष्टिस्थित्यन्तकर्मणि
देवकिन्नरगन्धर्वा पितृयक्षास्तु तुम्बुरु मुनयोऽपि न जानन्ते गुरुशुश्रूषणे विधिम् तार्किकाश्छन्दश्चैव दैवज्ञा कर्मठा प्रिये लौकिकास्ते न जानन्ते गुरुतत्त्वम् निराकुलम् महाहङ्कारगर्वेण ततो विद्याबलेन च भ्रमन्ते तस्मिन् संसार घटे यन्त्रम् यथा पुनः यज्ञिनोऽपि न मुक्ता स्युः न मुक्ता योगिनस्तथा तापसा अपि नो मुक्ता गुरुतत्त्वान् पराङ्मुखा न मुक्तास्तु गन्धर्वा पितृयक्षास्तु चारणा ऋषया सिद्धदेवाद्या गुरुसेवा पराङ्मुखा इति श्री स्कन्दपुराणे उत्तरखण्डे उमामहेश्वर संवादे श्री गुरुगीतायां प्रथमोऽध्याय अथ द्वितीयोऽध्याय ध्यानं शृणु महादेवी सर्वानन्दप्रदायकम् सर्वसौख्यकरं चैव भुक्तिमुक्तिप्रदायकम् श्रीमत्परं ब्रह्मगुरुं स्मरामि श्रीमत्परं ब्रह्मगुरुं भजामि श्रीमत्परं ब्रह्मगुरुं वदामि श्रीमत्परं ब्रह्मगुरुं नमामि ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि इदं भुञ्जे कर्णिकमध्य संस्थे सिंहासने संस्थित दिव्यमूर्तिं ध्यायेद्गुरुं चन्द्रकलाप्रकाशं सच्चित्सुखाभीष्टवरं दधानम् श्वेताम्बरं श्वेतविलेपपुष्पं मुक्ताविभूषं मुदितं द्विनेत्रं वामाङ्कपीठस्थितदिव्यशक्तिं मन्दस्मितं पूर्णकृपानिधानं ज्ञानस्वरूपं निजभावयुक्तम् आनन्दमानन्दकरं प्रसन्नं योगीन्द्रमेड्यं भवरोगवेद्यं श्रीमद्गुरुं नित्यमहं नमामि वन्दे गुरूणां चरणारविन्दं सन्दर्शित स्वात्मसुखाम्बुधीनां जनस्य येषां गुलिकायमानं संसारहालाहलमोहशान्ते यस्मिन् सृष्टिस्थितिविन्दस्य निग्रहानुग्रहात्मकम् कृत्यं पञ्चविधं शाश्वत भासते तं गुरुं भजेत् पादाब्जे सर्वसंसार दावकालानलं स्वके ब्रह्मरन्ध्रे स्थितं भोज मध्यस्थं चन्द्रमण्डलम् अकथादित्रिरेखाब्जे सहस्रदलमण्डले हंसपार्श्वत्रिकोणे च स्मरेत् तन्मध्यगं गुरुं नित्यं क्षुद्धं निराभासं निराकारं निरञ्जनं नित्यबोधं चिदानन्दं गुरुब्रह्मा नमाम्यहम् सकलभुवनश्रेष्ठे कल्पिताशेषसृष्टे निखिलनिगमदृष्टे सत्पदार्थैकश्रेष्ठे अतद्गुणपरमेष्टे सत्पदार्थैकदृष्टे भवगुणपरमेष्टे मोक्षमार्गैकदृष्टे कलभुवनरङ्गस्थापनास्तम्भयष्टे सकरुणरसवृष्टे स्तत्त्वमाला समष्टे सकलसमयसृष्टे सच्चिदानन्ददृष्टे निवसतु मयि नित्यं श्रीगुरोर्दिव्यदृष्टे न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं शिवशासनतः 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 इदमेव शिवमिदमेव शिवम् इदमेव शिवमिदमेव शिवम् हरिशासनतो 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 हरिशासनतः
विदितं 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 विजनं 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 विदिशासनतो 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 विदिशासनतः एवं विदं गुरुं ध्यात्वा ज्ञानमुत्पद्यते स्वयं तदा गुरुपदेशेन मुक्तोऽहमिति भावयेत् गुरुपदिष्टमार्गेण मनः शुद्धिं तु कारयेत् अनित्यं खण्डयेत् सर्वं यत्किञ्चित् सदात्मगोचरम् ज्ञेयं सर्वं प्रतीतं च ज्ञानं च मन उच्यते ज्ञानं ज्ञेयं समं कुर्यान् नान्यपन्था द्वितीयक किमत्र बहुनोक्तेन शास्त्रकोटेशतैरपि दुर्लभा चित्तविश्रान्ते विना गुरुकृपां परां करुणा खड्गपातेन छित्त्वा पाशाष्टकं शिशो सम्यग्गानन्दजनकः सद्गुरुः सोऽभिधीयते एवं श्रुत्वा महादेवी गुरुनिन्दां करोति स याति नरकान् घोरान् यावत् चन्द्रादिवाकरो यावत् कल्पान्तको देहात् तावत् देवी गुरुं स्मरेत् गुरुलोपान् कर्तव्य स्वच्छन्दो यदि वा भवेत् हुङ्कारेण न वक्तव्यं प्राज्ञशिष्यै कदाचन गुरोरग्र न वक्तव्यम् असत्यं तु कदाचन गुरुं त्वं कृत्य हुङ्कृत्य गुरु सान्निध्य भाषण अरण्ये निर्जले देशे सम्भवेत् ब्रह्म राक्षस अद्वैतं भावये नित्यं सर्वावस्थासु सर्वदा कदाचिदपि नो कुर्यादद्वैतं गुरुसन्निधौ दृश्यविस्मृतिपर्यन्तं कुर्याद् गुरुपदार्चनम् तादृशस्यैव कैवल्यं न च तद्वातिरेकिणा अपि सम्पूर्णतत्त्वज्ञो गुरुत्यागी भवेद्यदा भवत्येव हि तस्यान्त काले विक्षेपमुत्कटम् गुरुकार्यं न लङ्घेत न पृष्ट्वा कार्यमाचरे न ह्युत्तिष्ठेत् दिशे नत्वा गुरुसद्भवशोभिता गुरौ सति स्वयं देवी परेषां तु कदाचन उपदेशं न वै कुर्यात् तथा चेद्राक्षसो भवेत् न गुरोराश्रमे कुर्यात् दुष्पानं परिसर्पणम् दीक्षा व्याख्या प्रभुत्वादि गुरोराज्ञां न कारयेत् नोपाशमं च पर्यङ्कं न च पादप्रसारणम् नाङ्गभोगादिकं कुर्यान् न लीलामपरामपि गुरूणां सदसदवापे यदुक्तं तन्न लङ्घयेत् कुर्वन्नाज्ञं दिवा रात्रो दासवन्नेव सेद्गुरो अदत्तं न गुरोर्दव्यमुपभुञ्जेत कर्हिचित् दत्ते च रङ्कवद्ग्राह्यं प्राणोप्येतेन लभ्यते पादुकासनशय्यादि गुरुणा यदभीष्टितम् नमस्कुर्वीत् तत्सर्वं पादाभ्यां न स्पृशेत् क्वचित् गच्छतः पृष्ठतो गच्छेत् गुरुच्छायां न लङ्घयेत् नोल्बणं धारयेद्वेषं नालङ्कारास्तलोल्बणान् गुरुनिन्दाकरं दृष्ट्वा धावयेदथ वासयेत् स्थानं त्वाप्तत्परे त्याज्यं जिह्वाच्छेदाक्षमो यदि नोच्छिष्टं कस्यचिद्देयं गुरोराज्ञं न च त्यजेत् कृष्णमुच्छिष्टमादाय हविर्भद्भक्षयेत् स्वयं नानृतं नाप्रियं चैव न गर्वं नापि वा बहु न नियोगदरं ब्रूयात् गुरोराज्ञं विभावयेत् प्रभो देवकुलेशानां स्वामिन् राजन् कुलेश्वर इति सम्बोधनैर्भीतो सच्चरेत् गुरुसन्निधौ मुनिभिः पन्नगैर्वापि सुरैर्वा शापितो यदि कालमृत्युभयाद्व्यापि गुरु सन्त्राति पार्वती अशक्ता हि सुराद्याश्च यशक्तः मुनयस्तथा
गुरुशापोपपन्नस्यं रक्षणाय च कुत्रचित् मन्त्रराजमिदं देवी गुरुरित्यक्षरद्वयम् स्मृतिवेदपुराणानां सारमेव न संशय सत्कारमानपूजार्थं दण्डकाशयधारणा स सन्न्यासी न वक्तव्य सन्न्यासी ज्ञानतत्पर विजानन्ति महावाक्यं गुरुश्चरणसेवया ते वै सन्न्यासिना प्रोक्ता इतरे वेशधारिणा नित्यं ब्रह्म निराकारं निर्गुणं सत्यचिद्धनं यः साक्षात्कुरुते लोके गुरुत्वं तस्य शोभते गुरुप्रसादतः स्वात्मन् यात्मा रामनिरीक्षणात् समतामुक्तिमार्गेण स्वात्मज्ञानं प्रवर्तते आब्रह्मस्तम्भपर्यन्तं परमात्मा स्वरूपकं स्थावरं जङ्गमं चैव प्रणमामि जगन्मयं वन्देऽहं सच्चिदानन्दं भावातीतं जगद्गुरुं नित्यं पूर्णं निराकारं निर्गुणं स्वात्मसंस्थितं परात्परतरं ध्यायेन् नित्यमानन्दकारकम् हृदयाकाशमध्यस्थं शुद्धस्फटिकसन्निभं स्फाटिके स्फाटिकं रूपं दर्पणे दर्पणो यथा तथात्मने चिदाकार मानन्दं सोऽहमित्युत अङ्गुष्ठमात्रं पुरुषं ध्यायेच्च चिन्मयं हृदि तत्र स्फुरति यो भाव शृणु तत्कथयामि ते अजोऽहमरोऽहं च ह्यनादिनिधनो ह्ययम् अविकारश्चिदानन्दो ह्यणीयान्महतो महान् अपूर्वमपरं नित्यं स्वयं ज्योतिर्निरामयं विरजं परमाकाशं ध्रुवमानन्दमव्ययम् अगोचरं तथा गम्यं नामरूपाविवर्जितं निःशब्दं तु बीजानीयात् स्वभावात् ब्रह्म पार्वती यथा गन्धस्वभावत्वं कर्पूरकुसुमादिषु शीतोष्णस्वभावत्वं तथा ब्रह्मणि शाश्वतं यथा निजस्वभावेन कुण्डलकटकादय सुवर्णत्वेन तिष्ठन्ति तथाहं ब्रह्म शाश्वतं स्वयं तथा विदो भूत्वा स्थातव्यं यत्र कुत्रचित् कीटो भृङ्ग इव ध्यानाद् यथा भवति तादृश गुरुध्यानं तथा कृत्वा स्वयं ब्रह्ममयो भवेत् पिण्डे पदे तथा रूपे मुक्तास्ते नात्र संशय पार्वती उवाच पिण्डं किं तु महादेव पदं किं समुदाहृतं रूपातीतं च रूपं किम् एतद्दाख्याहि शङ्कर महादेव उवाच पिण्डं कुण्डलिनी शक्ति पदं हंसामुदाहृतं रूपं बिन्दुरिति ज्ञेयं रूपातीतं निरञ्जनं पिण्डे मुक्ता पदे मुक्ता रूपे मुक्ता वरानने रूपातीते तु ये मुक्ता ते मुक्ता नात्र संशय गुरुर्ध्यानेनैव नित्यं देहि ब्रह्ममयो भवेत् स्थितश्च यत्र कुत्रापि मुक्तो सौ नात्र संशय ज्ञानं स्वानुभवः शान्तिर्वैराग्यं वक्तृता धृतिः षड्गुणैश्वर्ययुक्तो हि भगवान् श्रीगुरुः प्रिये गुरुः शिवो गुरुर्देवो गुरुर्बन्धुः शरीरिणां गुरुरात्मा गुरुर्जीवो गुरोरन्यन्न विद्यते एकाकी निःस्पृहः शान्तिश्चिन्ता सूयादिवर्जितः बाल्यभावेन यो भाति ब्रह्मज्ञानी स उच्यते न सुखं वेदशास्त्रेषु न सुखं मन्त्रयन्त्रके गुरोः प्रसादादन्यत्र सुखं नास्ति महीतले चार्वाकवैष्णवमते सुखं प्रभाकरे नहि गुरोपादान्तिके यद्वत् सुखं वेदान्तसम्मतम्
न तत्सुखं सुरेन्द्रस्य न सुखं चक्रवर्तिनां यत्सुखं वीतरागस्य मुनिरेकान्तवासिना नित्यं ब्रह्मरसं पीत्वा तृप्तो यः परमात्मनि इन्द्रं च मन्यते तुच्छं नृपाणां तत्र का कथा यथा परमकैवल्यं गुरुमार्गेण वै भवेत् गुरुभक्तिरतः कार्या सर्वदा मोक्षकाङ्क्षिभिः एक एवाद्वितीयोऽहं गुरुवाक्येन निश्चितः एवमभ्यस्यता नित्यं न सेव्यं वैवनान्तरम् अभ्यासान्निमिषेणैवं समाधिमधिगच्छति आजन्मजनितं पापं तत्क्षणादेव नश्यति किमावाहनमवक्ते व्यापकं किं विसर्जनम् अमूर्ता च कथं पूजा कथं ध्यानं निरामये गुरुर्विष्णुः सत्त्वमयो राजसश्चतुराननः तामसो रुद्ररूपेण सृजत्यवतिहन्ति च स्वयं ब्रह्ममयो भूत्वा तत्परं नावलोकयेत् परात्परतरं नान्यत् सर्वगं च निरामयम् तस्यावलोकनं प्राप्य सर्वसङ्गविवर्जिता एकाकी निष्प्रियः शान्त स्थातव्यं तत्प्रसादतः लब्ध्वं वाथ न लब्ध्वं वा स्वल्पं वा बहुलं तथा निष्कामेनैव भोक्तव्यं सदा सन्तुष्टमानस सर्वज्ञपदमित्याहुर्देहि सर्वमयो भुवि सदानन्दः सदा शान्तो रमते यत्र कुत्रचित् यत्रैव तिष्ठते सोऽपि स देश पुण्यभाजनः मुक्तस्य लक्षणं देवी तवाग्रे कथितं मया उपदेशस्त्वयं देवी गुरुमार्गेण मुक्तिदा गुरुभक्तिस्तथात्यन्ता कर्तव्या वै मनीषिभिः नित्ययुक्ताश्रय सर्वो वेदकृत् सर्ववेदकृत् स्वपरज्ञानदाता च तं वन्दे गुरुमीश्वरम् यद्यप्यधीता निगमाः षडङ्गा आगमः प्रिये अध्यात्मादीनि शास्त्राणि ज्ञानं नास्ति गुरुं विना शिवपूजारतो वापि विष्णुपूजारतोऽथवा गुरुतत्त्वविहीनश्च तत्सर्वं व्यर्थमेव हि शिवस्वरूपमज्ञात्वा शिवपूजा कृता यदि सा पूजा नाम मात्रं स्यात् चित्रदीपा इव प्रिये सर्वं स्यात् सफलं कर्म गुरुदीक्षा प्रभावतः गुरुलाभात् सर्वलाभो गुरुहीनस्तु बालिश गुरुहीनः पशुकीट पतंगो वक्तुमर्हति शिवरूपं स्वरूपं च न जानाते यतः स्वयं तस्मात् सर्वप्रयत्नेन सर्वसङ्गविवर्जिता विहाय शास्त्रजालानि गुरुमेव समाश्रयेत् निरस्तः सर्वसन्देहो एकीकृत्य सुदर्शनम् रहस्यं यो दर्शयति भजामि गुरुमीश्वरम् ज्ञानहीनो गुरुस्त्याजो मिथ्यावादी विडम्बक स्वविशान्तिं न जानाति परशान्तिं करोति किम् शिलायाः किं परं ज्ञान शिलासङ्गप्रतारणे स्वयं तर्तुं न जानाति परं निस्तारयेत् कथम् न वन्दनीयास्ते कष्टं दर्शनाद्भ्रान्तिकारका वर्जयेतान् गुरुन् दूरे धीरानेव समाशयेत् पाखण्डिनः पापरताः नास्तिका भेदबुद्धया स्त्रीलम्पटा दुराचारा कृतघ्ना बकभृत्तया कर्मभ्रष्टा क्षमा नष्टा निन्द्यतर्क्यश्च वादिनाम् कामिनः क्रोधिनश्चैव हिंस्राश्चण्डा शठास्तथा ज्ञानलुप्ता न कर्तव्या महापापास्तथा प्रिये एभ्यो भिन्नो गुरुः सेव्य
एकभक्त्या विचार्य च शिष्यादन्यत्र देवेशि न वदेद्यस्य कस्यचित् नराणां च फलप्राप्तो भक्तिरेव हि कारणम् गूढो दृढश्च प्रीतश्च मौनेन सोऽसमाहिता सकृत्कामगतौ वापि पञ्चधा गुरुरीरितः सर्वं गुरुमुखाल्लब्धं सफलं पापनाशनम् यद्यदात्महितं वस्तु तत्तद्द्रव्यं न वञ्चयेत् गुरुदेवार्पणं वस्तु तेन तुष्टोऽस्मि सुव्रते श्रीगुरोः पादुकां मुद्रां मूलमन्त्रं च गोपयेत् नतास्मि ते नाथ पदारविन्दं बुद्धिन्द्रिया प्राणमनो वचोभि यच्चिन्त्यते भावित आत्मयुक्तो मुमोक्षिभे कर्ममयोपशान्ति अनेन यद्भवेत् कार्यं तद्वदामि तव प्रिये लोकोपकारकं देवी लौकिकं तु विवर्जये लौकिकाद्धर्मतो याति ज्ञानहीनो भवर्णवे ज्ञानभावे च यत्सर्वं कर्म निष्कर्म संयति इमां तु भक्तिभावेन पठेद्वे शृणुयादपि लिखित्वा यत्प्रदानेन तत्सर्वं फलमश्नुते गुरुगीतामिमां देवी हृदि नित्यं विभावय महाव्याधिगतैर्दुःखे सर्वदा प्रजपिन्मुदा गुरुगीताक्षरैकैकं मन्त्रराजमिदं प्रिये अन्ये च विविधा मन्त्राः कलां नार्हन्ति षोडशीम् अनन्तफलमाप्नोति गुरुगीता जपेन तु सर्वपापहरा देवी सर्वदारिद्र्यनाशिनी अकालमृत्युहर्ति च सर्वसङ्कटनाशिनी यक्षराक्षसभूतादि चोरव्याघ्रविघातिनी सर्वोपद्रवकुष्ठादि दुष्टदोषनिवारिणी यत्फलं गुरुसान्निध्यात् तत्फलं पठनात् भवेत् महाव्याधिहरा सर्वा विभूते सिद्धिदा भवेत् अथवा मोहने वश्ये स्वयमेव जपेत् सदा कुशदुर्वासने देवी यासने शुभ्रकम्बले उपवश्य ततो देवी जपेदेकाग्रमानसा शुक्लं सर्वत्र वै प्रोक्तं वश्ये रक्तासनं प्रिये पद्मासने जपेन्नित्यं शान्तिवश्यकरं परम् वस्त्रासने च दारिद्र्यं पाषाणे रोगसम्भव मेदिन्यं दुःखमाप्नोति काष्ठे भवति निष्फलम् कृष्णाजिने ज्ञानसिद्धिर्मोक्षशीर्व्याघ्रचर्मणि कुशासने ज्ञानसिद्धि सर्वसिद्धिस्तु कम्बले आग्नेयां कर्षणं चैव वायव्यां शत्रुनाशनं नैऋत्यं दर्शनं चैव ईशान्यं ज्ञानमेव च उदङ्मुख शान्तिजप्ये वश्ये पूर्वमुखस्तथा यम्ये तु मारणं प्रोक्तं पश्चिमे च धनागमा मोहनं सर्वभूतानां बन्धमोक्षकरं परम् देवराज्ञं प्रियकरं राजानं वशमानयेत् मुखस्तम्भकरं चैव गुणानां च विवर्धनम् दुष्कर्मनाशनं चैव तथा सत्कर्म सिद्धिदम् असिद्धं साधयेत् कार्यं नवग्रहभयापहम् दुःस्वप्ननाशनं चैव सुस्वप्नफलदायकम् मोहशान्तिकरं चैव बन्धमोक्षकरं परम् स्वरूपज्ञाननिलयं गीताशास्त्रमिदं शिवे यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चयम् नित्यं सौभाग्यदं पुण्यं तापत्रयकुलापहम् सर्वशान्तिकरं नित्यं तथा वन्द्यासु पुत्रदम् अवैधव्यकरं स्त्रीणां सौभाग्यस्य विवर्धनम् आयुरारोग्यमैश्वर्यं पुत्रपौत्रप्रवर्धनम्
निष्कामजापि विधवा पठेन्मोक्षमवाप्नुयात् अवेदव्यं स कामातो लभते चान्यजन्मनि सर्वदुःखमयं विघ्नं नाशयित्तापहारकं सर्वपापप्रशमनं धर्मकामार्थमोक्षदं यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं काम्यानां कामधेनुर्वै कल्पिते कल्पपादप चिन्तामणिश्चिन्तितस्य सर्वमङ्गलकारकं लिखित्वा पूजयेद्यस्तु मोक्षश्रियमवाप्नुयात् गुरुभक्तिर्विशेषेण जायते हृदि सर्वदा जपन्ति शाक्ताः सौराश्च गणपत्याश्च वैष्णवा शैवाः पाशुपता सर्वे सत्यं सत्यं न संशय इति श्री स्कंदपुराणे उत्तरखंडे उमामहेश्वर संवादे श्री गुरुगीतायां द्वितीयोऽध्याय अथ तृतीयः अध्याय अथ काम्यजपस्थानं कथयामि वरानने सागरान्ते सरित्तीरे तीर्थे हरिहरालये शक्तिदेवालये गोष्ठे सर्वदेवालये शुभे वटस्य धात्र्या मूले वा मठे वृन्दावने तथा पवित्रे निर्मले देशे नित्यानुष्ठानतोऽपि वा निर्वेदनेन मौनेन जपमेतत्समारभेत् जाप्येन जयमाप्नोति जपसिद्धिं फलं तथा हीनं कर्म त्यजेत् सर्वं गर्हितस्थानमेव च श्मशाने बिल्वमूले वा वटमूलान्तिके तथा सिद्ध्यन्ति कानके मूले च्यूतवृक्षस्य सन्निधौ पीतासनं मोहने तु ह्यसितं चाभिचारिके ज्ञेयं शुक्लं च शान्त्यर्थं वश्ये रक्तं प्रकीर्तितं जपं हीनासनं कुर्वत् हीनकर्म फलप्रदं गुरुगीतं प्रयाणे वा संग्रामे रिपुसङ्कटे जपं जयमवाप्नोते मरणे मुक्तिदायिका सर्वकर्माणि सिद्ध्यन्ते गुरुपुत्रेण संशय गुरुमन्त्रो मुखे यस्य तस्य सिद्ध्यन्ति नान्यथा दीक्षया सर्वकर्माणि सिद्ध्यन्ति गुरुपुत्रके भवमूलविनाशाय चाष्टपाशनिवृत्तये गुरुगीतं वसिष्ठानं तत्त्वज्ञ कुरुते सदा स एवं सद्गुरु साक्षात् सदसद्ब्रह्मवित्तम तस्य स्थानानि सर्वाणि पवित्राणि न संशय सर्वशुद्ध पवित्रोऽसो स्वभावाद्यत्र तिष्ठति तत्र देवगणाः सर्वे क्षित्रपीठे चरन्ति च आसनस्थाशयाना वा गच्छन्तस्तिष्ठन्तोऽपि वा अश्वारूढाः गजारूढा सुषुप्ता जाग्रतोऽपि वा शुचिभूता ज्ञानवन्तो गुरुगीता जपन्ति ये तेषां दर्शन संस्पर्शात् दिव्यज्ञानं प्रजायते समुद्रे वै यथा तोयं क्षीरे क्षीरं जले जलं भिन्ने कुम्भे यथाकाशं तथात्मा परमात्मने तथैव ज्ञानवान् जीव परमात्मनि सर्वदा ऐक्येन रमते ज्ञाने यत्र कुत्र दिवानिशम् एवं विदो महायुक्ता सर्वत्र वर्तते सदा तस्मात् सर्वप्रकारेण गुरुभक्तिं समाचरेत् गुरुसन्तोषणादेव मुक्तो भवति पार्वती अणिमादेषु भोक्तृत्वं कृपया देवि जायते साम्येन रमते ज्ञानी दिवा वा यदि वा निशि एवं विदो महामौने त्रैलोक्य समतं व्रजेत् अर्थात् संसारिणः सर्वे गुरुगीता जपेन तो सर्वान् कामांस्तु भुञ्जन्ते त्रिसत्यं मम भाषितम् सत्यं सत्यं पुनः सत्यं
धर्मसारं मयोदितम् गुरुगीता समं स्तोत्रम् नास्ति तत्त्वं गुरोः पदम् गुरुर्देवो गुरुर्धर्मो गुरौ निष्ठा परं तपः गुरोः परतरं नास्ते त्रिवारं कथयामि ते धन्या माता पिता धन्यो गोत्रं धन्यं कुलोद्भव धन्या च वसुधा देवी यत्र स्याद्गुरुभक्तता आकल्पजन्मकोटीनां यज्ञव्रततपः क्रिया ता सर्वा सफला देवी गुरुसन्तोषमात्रता शरीरमिन्द्रियं प्राणश्चार्थ स्वजनबन्धुता मातृकुलं पितृकुलं गुरुरेव न संशय मन्दभाग्या ह्यशक्ताश्च ये जनाः नानुमन्वते गुरुसेवासु मुखाः पच्यन्ते नरकेषु च विद्याधनं बलं चैव तेषां भाग्यं निरर्थकम् येषां गुरुकृपा नास्ति अधो गच्छन्ति पार्वती ब्रह्मा विष्णुश्च रुद्रश्च देवताः पितृकिन्नरः सिद्धचारणयक्षाश्च अन्ये च मुनयो जनाः गुरुभावः परं तीर्थम् अन्यर्थं निरर्थकम् सर्वतीर्थमयं देवी श्रीगुरोश्चरणाम्बुजम् कन्या भोगरता मन्दा स्वकान्तायाः पराङ्मुखा अतः परं मया देवी कथितन्न मम प्रिये इदं रहस्यमस्पष्टम् वक्तव्यं च वरानने सुगोप्यं च तवाग्रेतो ममात्मा प्रीतये सते स्वामी मुख्य गणेशाद्यान् वैष्णवादीश्च पार्वते न वक्तव्यं महामाये पादस्पर्शं कुरुष्व मे अभक्ते वञ्चके धूर्ते पाखण्डे नास्तिकादिषु मनसापि न वक्तव्या गुरुगीता कदाचन गुरवो बहवः सन्ति शिष्यवित्तापहारका तमेकं दुर्लभं मन्ये शिष्यहितापहारकम् चातुर्यवान् विवेकी च अध्यात्मज्ञानवान् शुचि मानसं निर्मलं यस्य गुरुत्वं तस्य शोभते गुरवो निर्मलाः शान्ता साधवो मितभाषिणा कामक्रोधविनिर्मुक्ता सदाचारः चितेन्द्रिया सूत्रकादि प्रभेदेन गुरवो बहुधा स्मृता स्वयं सम्यक् परीक्ष्याता तत्त्वनिष्ठं भजेत्सुदे वर्णजालमिदं तद्वद् बाह्यशास्त्रं तु लौकिकम् यस्मिन् देवि समभ्यस्तं स गुरुः सूचकः स्मृता वर्णाश्रमोचितं विद्यां धर्माधर्मविधायिनीं प्रवक्तारं गुरुं विद्ये वाचकं तित्ति पार्वती पचाक्षर्यादिमन्त्राणामुपदेष्टा तु पार्वती स गुरुर्बोधको भूयादुभयोरयमुत्तमा मोहमारणवस्यादि तुच्छमन्त्रोपदर्शिनम् निषिद्ध गुरुरित्याहु पण्डितास्तत्त्वदर्शिना अनित्यामिति निर्दिश्य संसारं सङ्कटालयम् वैराग्यपथदर्शीय स गुरुर्विहितः प्रिये तत्त्वमस्यादिवाक्यानामुपदेष्टा तु पार्वती कारणाख्यो गुरुः प्रोक्तो भवरोगनिवारक सर्वसन्देहसन्दोह निर्मूलना विचक्षणा जन्ममृत्युभयज्ञो य स गुरुः परमो मतः बहुजन्मकृतात् पुण्याल् लभ्यते सौ महागुरु लब्ध्वं न पुनर्याते शिष्य संसारबन्धनम् एवं बहुविधा लोके गुरवः सन्ति पार्वती तेषु सर्वप्रयत्नेन सेव्यो हि परमो गुरु निषिद्ध गुरुशिष्यस्तु दुष्टसङ्कल्पदूषिता ब्रह्मप्रलयपर्यन्तं न पुनर्याति मर्त्यताम् एवं श्रुत्वा महादेवी महादेववचस्तथा अत्यन्त्य विह्वलमना शङ्करं परिपृच्छति
पार्वत्योवाच नमस्ते देवदेवात्र श्रोतव्यं किञ्चिदस्ति मे श्रुत्वा त्वद्वाक्यमधुना वृषं स्याद्विह्वलं मना स्वयं मूढा मृत्युभीताः सुकृताद्विरतिं गता देवान्यसिद्ध गुरुगा यदि तेषां तु का गति महादेव उवाच शृणु तत्त्वमिदं देवी यदा स्याद्विरतो नरः तदा सावधिकारीति प्रोच्यते श्रुतिमस्तके अखण्डैकरसं ब्रह्म नित्यमुक्तं निरामयम् स्वस्मिन् सन्दर्शितं येन स भवेदस्य देशिका जलानां सागरो राजा यथा भवति पार्वती गुरूणां तत्र सर्वेषां राजायं परमो गुरु मोहादिरहिता शान्तो नित्यतृप्तो निराशय त्रिणेकृत ब्रह्म विष्णु वैभवः परमो गुरु सर्वकालविदेशेषु स्वतन्त्रो निश्चलः सुखी अखण्डेकरसा स्वार्ध तृप्तो हि परमो गुरु द्वैत्वाद्वैत विनिर्मुक्त स्वानुभूते प्रकाशवान् अज्ञानान्धमतश्चेत्ता सर्वज्ञ परमो गुरु यस्य दर्शनमात्रेण मनसः स्यात् प्रसन्नता स्वयं भूयाद्रिते शान्ते स भवेत् परमो गुरु सिद्धिजालं समालोक्य योगिनां मन्त्रवादिनां तुच्छाकारमनोवृत्तिर्यस्यासौ परमो गुरु स्वशरीरं शवं पश्यन् तथा स्वात्मानमद्वयम् यः स्त्रीकनकमोहग्न स भवेत् परमो गुरु मौनी वाग्मीति तत्त्वज्ञो द्विधा भीषणु पार्वती न करिन्मौनिना लाभो लोकेऽस्मिन् भवति प्रिये वाग्मीत्युत्कट संसार सागरोत्तारणक्षमा यतोऽसौ संशयच्छेत्ता शास्त्रयुक्त्यनुभूतिभिः गुरुनाम जपा देवी बहुजन्मर्जितान्यपि पापानि विलयं यान्ति नास्ति सन्देहमण्वपि श्रीगुरो सदृशं दैवं श्रीगुरो सदृशः पिता गुरुध्यानसमं कर्म नास्ति नास्ति महीतले कुलं धनं बलं शास्त्रं बान्धवास्योद्धरा इमे मरणेनोपयुज्यन्ते गुरुरेको हि तारक कुलमेव पवित्रं स्यात् सत्यं स्वगुरुसेवया तृप्ता शुष्कला देवा ब्रह्माद्या गुरुतर्पणात् गुरुरेको हि जानाति स्वरूपं देवमव्ययम् तज्ज्ञानं यत्प्रसादेन नान्यथा शास्त्रकोटिभिः स्वरूपज्ञानशून्येन कृतमप्यकृतं भवेत् तपोजपादिकं देवी सकलं बालजल्पवत् शिवं केचिद्धरिं केचित् विधिं केचित्तु केचन शक्तिं देवमिति ज्ञात्वा विवदन्ते वृथा नरा न जानन्ते परं तत्त्वं गुरुदीक्षा पराङ्मुखा भ्रान्ता पशो समायेते स्वपरिज्ञानवर्जिता तस्मात् कैवल्यसिद्ध्यर्थं गुरुमेव भजेत् प्रिये गुरुं विना न जानन्ते मूढास्तत्परमं पदम् भिद्यते हृदयगन्ते छिद्यन्ते सर्वसंशया क्षीयन्ते सर्वकर्माणि गुरोः करुणया शिवे कृताया गुरुभक्तेस्तु वेदशास्त्रानुसारत मुच्यते पातकाद् घोराद् गुरुभक्तो विशेषत दुःसङ्गं च परित्यज्य पापकर्मं परित्यजेत् चित्तचिह्नमिदं यस्य तस्य दीक्षा विधीयते चित्तत्यागनियुक्तश्च क्रोधगर्वविवर्जितः द्वैतभावपरित्यागी तस्य दीक्षा विधीयते एतल्लक्षणसंयुक्तं सर्वभूतहिते रतं निर्मलं जीवितं यस्य तस्य दीक्षा विधीयते क्रियया चान्वितं पूर्वं
दीक्षाजालं निरूपितं मन्त्रदीक्षाभिधं योगं साङ्गोपाङ्गं शिवोदितं क्रियया स्याद्विरहितां गुरुसायुज्यदायिनीं गुरुदीक्षां विना को वा गुरुत्वाचारपालक शक्तो न चापि शक्तो वा दैशिकाङ्ग्रेसमाश्रयात् तस्य जन्मास्ते सफलं भोगमोक्षफलप्रदम् अत्यन्तचित्तपक्वस्य श्रद्धा भक्तियुतस्य च प्रवक्तव्यमिदं देवी ममात्मा प्रीतये सदा रहस्यं सर्वशास्त्रेषु गीताशास्त्रमिदं शिवे सम्यक् परीक्ष्य वक्तव्यं साधकस्य मध्यात्मना सत्कर्म परिपाकाच्च चित्तशुद्धस्य धीमता साधकस्यैव वक्तव्या गुरुगीता प्रयत्नता नास्तिकाय कृतघ्नाय दाम्भिकाय शठाय च अभक्ताय विभक्ताय न वाच्येयं कदाचन स्त्रीलोलुपाय मूर्खाय कामोपहतचेतसे निन्दकाय च वक्तव्या गुरुगीता स्वभावतः सर्वपापप्रशमनं सर्वोपद्रववारकं जन्म मृत्युहरं देवी गीताशास्त्रमिदं शिवे श्रुतिसारमिदं देवी सर्वमुक्तं समासता नान्यथा सद्गते पुंसां विना गुरुपदं शिवे बहुजन्म कृता पापा दयमर्थो न रोचते जन्म बन्ध निवृत्त्यर्थं गुरुमेव भजेत् सदा अहमेव जगत् सर्वमहमेव परं पदम् एतज्ज्ञानं यतो भूयात् तं गुरुं प्रणमाम्यहम् अलं विकल्पैरहमेव केवलो मयि स्थितं विरमिदं चराचरम् इदं रहस्यं मम येन दर्शितं स वन्दनीयो गुरुरेव केवलम् यस्यान्तं नादिमध्यं न हि करचरणं नाम गोत्रं न श्रोत्रं नो जातिर्नैव वर्णो न भवति पुरुषो नो न पुंसं न च स्त्री नाकारं नो विकारं न हि जनिमरणं नास्ति पुण्यं न पापं नो तत्त्वं तत्त्वमेकं सहजसमरसं सद्गुरुं तं नमामि नित्याय सत्याय चिदात्मकाय नव्याय भव्याय परात्पराय शुद्धाय बुद्धाय निरञ्जनाय नमोऽस्य नित्यं गुरुशेखराय सच्चिदानन्दरूपाय व्यापिने परमात्मने नमः श्रीगुरुनाथाय प्रकाशानन्दमूर्तये सत्यानन्दस्वरूपाय बौधैकसुखकारिणे नमो वेदान्तवेद्याय गुरवे बुद्धिसाक्षिणे नमस्ते नाथ भगवन् शिवाय गुरुरूपिणे विद्यावतार संसिद्ध्ये स्वीकृतानेकविग्रह नवाय नवरूपाय परमार्थैकरूपिणे सर्वज्ञानतमो भेद भानवे चिद्घनायते स्वतन्त्राय दयाक्लिप्त विग्रहाय शिवात्मने परतन्त्राय भक्तानां भव्यानां भव्यरूपिणे विवेकिनां विवेकाय विमर्शाय विमर्शिनां प्रकाशिनां प्रकाशाय ज्ञानिनां ज्ञानरूपिणे पुरस्तत्पार्श्वयो पृष्ठे नमस्कुर्यादुपर्यध सदा सच्चित्तरूपेण विदेहि भवदार्शनम् श्रीगुरुं परमानन्दं वन्दे ह्यानन्दविग्रहम् यस्य सन्निधिमात्रेण चिदानन्दायते मनः नमोऽस्तु गुरवे तुभ्यं सहजानन्दरूपिणे यस्य वागमृतं हन्ते विषं संसारसंज्ञकम् नानायुक्तोपदेशेन तारिता शिष्यमन्तते तत्कृतासारवेदेन गुरुचित्पदमच्युतम् अच्युताय नमस्तुभ्यं
गुरवे परमात्मने सर्वतंत्र स्वतंत्राय चिद्घनानंदमूर्तये नमोच्युताय गुरवे विद्या विद्यास्वरूपिणे शिष्य सन्मार्ग पटवे कृपा पीयूष सिंधवे ओम अच्युताय गुरवे शिष्य संसार सेतवे भक्त कार्येक सिंहाय नमस्ते चित्सुखात्मने गुरुनाम समं दैवं न पिता न च बान्धवा गुरुनाम सम स्वामी निर्दिशं परमं पदम् एकाक्षर प्रदातारं यो गुरुं नैव मन्यते श्वानयोनिशतं गत्वा चाण्डालेष्वपि जायते गुरुत्यागात् भवेन्मृत्योर्मन्त्रत्यागात् दरिद्रता गुरुमन्त्र परित्यागी रौरवं नरकं व्रजेत् शिवक्रोधात् गुरोस्ताता गुरुक्रोधात् शिवो नहि तस्मात् सर्वप्रयत्नेन गुरोराज्ञा न लङ्घयेत् संसार सागर समुद्धरणेकमन्त्रम् ब्रह्मादिदेव मुनिपूजित सिद्धमन्त्रम् दारिद्र्य दुःख भवरोग विनाशमन्त्रम् वन्दे महाभयहरं गुरुराजमन्त्रम् सप्तकोटि महामन्त्रा रिक्तविभ्रंशकारका एक एव महामन्त्रो गुरुरित्यक्षरद्वयम् एवमुक्त्वा महादेव पार्वती पुनरब्रवीत् इदमेव परं तत्त्वं शृणु देवी सुखावहम् गुरुतत्त्वमिदं देवी सर्वमुक्तं समासत रहस्यमिदमावर्त्यन् न वदेद्यस्य कस्यचित् न मृषा स्यादियं देवी मदुक्तिः सत्यरूपिणी गुरुगीता समं स्तोत्रं नास्ति नास्ति महीतले गुरुगीतामिमां देवी भवदुःखविनाशिनीं गुरुदीक्षा विहीनस्य पुरतो न पठेत् क्वचित् रहस्यमत्यन्तरहस्यमेतन्न पापिना लाभ्यमिदं महेश्वरे अनेक जन्मार्जित पुण्यपाकात् गुरोस्तु तत्त्वं लभते मनुष्य यस्य प्रसादादहमेव सर्वं मय्येव सर्वं परिकल्पितं च इत्थं विजानामि सदात्मरूपं तस्याङ्घ्रिपद्मं प्रणतोऽस्मि नित्यम् अज्ञानातिमिरान्धस्य विषयाक्रान्तचेतस ज्ञानप्रभा प्रदानेन प्रसादं कुरु मे प्रभ इति श्री गुरुगीतायां तृतीयोऽध्याय इति श्री स्कन्दपुराणे उत्तरखण्डे ईश्वर पार्वती संवादे गुरुगीता समाप्त। श्री दादाजी महाराज अर्पणमस्तु। श्री दादाजी महाराज अर्पणमस्तु। श्री दादाजी महाराज अर्पणमस्तु। श्री गौरी शंकर जी महाराज की जय। श्री धूनी वाले दादाजी महाराज की जय। श्री सद्गुरु नारायण प्रभु की जय। श्री हरिहर भोले भगवान की जय। श्री गुरु भोले बाबा जी महाराज की जय। श्री मातु नर्मदे हर सच्चे दरबार की जय। अटाल छत्र की जय। ओम नमः पार्वती पतये हर हर महादेव। श्री गौ माता की जय।